न भृत्य न देवं न मर्त्य चिदानन्दरूपं नमो वीतरागम् न जन्म न मृत्युर्न मोहो न चिन्ता न क्षुद्रो न भीतो न कार्शं न स्थूलम् न स्वेदं न भेदं न वर्णं न श्रीमदुमा स्वामी विरचित मोक्षशास्त्र तत्त्वार्थसूत्रम् कर्तुं समं विगतशक्तिरभिप्रवर्तः प्रीत्यात्मवीर्यमविचार्य बृहीं बृहेन्द्रम् नाद्येदिकं निजशिशो परिपालनार्थम् अल्पश्रुतं श्रुतवतां परिहासदाम द्वद्भक्तिरेव मुगरीकुरुते फलान्मां यत्को किल किल मतौ मधुरं विरौदी तच्चारुचूतकलिका निगरैकहेतुः ध्वस्तं स्तभेन भवसन्नति सन्निबद्धं पापं क्षणाशयमुपैति शरीरपाजाम् आग्रान्तलोकमलिनीलमशेषमास् सूर्यां सुभिन्नमिव सार्वरमन्तकारम् मद्वेदिनादसवसं सवनं मयेत मारभ्यते तनुतिहापि तव प्रसादात् चेतो हरिष्ठति सतां नलिनीतलेषु मुक्ता फलच्युतिमुपैति ननूत बिन्दुः आसां सवस्तवनहस्त समस्त दोषं द्वत्सं कथापि जगतां तुरितानि हन्ति दूरे सहस्रकिरणः गुरुते प्रभैव भस्माकरेषु जलजानि विगासभाञ्जी नात्यद्भुतं भुवन श्रीमदुमा स्वामी विरचित मोक्षशास्त्र तत्त्वार्थसूत्रम्